श्री श्रीमङ्गलगौरीस्तोत्रम् देवी त्वदीयचरणाम्बुजरेणुगौरीं भालस्थलीं वहति यः प्रणतिप्रवीणः जन्मान्तरेऽपि रचनीकरचारुलेखा तां गौरयत्यतितरां किल किलतस्य पुंसः श्रीमङ्गले सकलमङ्गलजन्मभूमे श्रीमङ्गले सकलकल्मषतूलवह्ने श्रीमङ्गले सकलदानवदर्पहन्त्री श्रीमङ्गलेऽखिलमिदम् परिपाहि विश्वम् विश्वेश्वरी त्वमसि विश्वजनस्य कर्त्री त्वम् पालयत् रसितथा प्रलयेऽपि हन्त्रे त्वन्नामकीर्तनसमुल्लसदच्छपुण्य स्रोतस्विनी हरति पातककूलवृक्षान् मातर्भवानि भवती भवती व्रधुःकसम्भारहारिणी शरण्यमिहास्ति नान्या तयेव भुवनेषु तयेव मान्य येषु स्फुरेत्तव शुभः करुणा कटाक्षः ये त्वा स्मरन्ति सततम् सहजप्रकाशाम् काशीपुरीस्तिमतीम् न तमोक्षलक्ष्मीम् ताम् संस्मरेत् स्मरहरो रक्षणविचक्षणपात्रभूतान् मातस्तवाङ्घ्रियुगलम् विमलं हृदिस्तम् यस्यास्ति तस्य भुवनम् सकलम् करस्तम् यो नाम ते जयेति मङ्गलगौरिनित्यम् सिद्यष्टकम् न परिमुञ्चति तस्य गेहम् त्वं देवी वेदजननी प्रणवस्वरूपा गायत्यसि त्वमसि वै द्विजकामधेनुः त्वम् व्याहृतितयमिहाखिलकर्म स्वाहा स्वधासि सुमनः पितृतृप्तिहेतुः गौरीत्वमेव शशिमौळिनि वेधसि त्वम् सावित्र्यसि त्वमसि चक्रिणी चारुलक्ष्मीः काश्याम् त्वमस्य मलरूपिणि मोक्षलक्ष्मीः त्वम् मे शरण्यमिह मङ्गलगौरिमातः स्तुत्वेति ताम् स्मरहरार्थशरीरशोभाम् श्रीमङ्गलाष्टकमहास्तवनेन भानुः देवीञ्च देवमसकृत्परितः प्रणम्य तूष्णीम् बभूव सविता शिवयो पुरस्तात् इति श्रीस्कान्दपुराणे काशीखण्डे रविकृतश्रीमङ्गलगौरीस्तोत्रम्